सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ओम श्री गुरुभ्यो नमः। इति श्रीमद्भागवत महापुराणं दशमस्कन्धः अथ एकादशोऽध्यायः। श्रीशुक उवाच गोपानन्दाधय श्रुत्वा द्रुमयोः पततो रवं तत्र जग्मुः कुरुश्रेष्ठ निर्घातभयशङ्किताः भूम्यां निपतितौ तत्र ददृशोर्यमलार्जुनौ बभ्रमुस्तध विज्ञाय लक्ष्यं पतनकारणम् उलूकलं विकर्षन्तं दाम्ना बद्धं च बालकम् कस्येदं कुताश्चर्यम् उत्पातयिति कातराः बालावूचूरनेनेति तिर्यग्गतमुलूकलं विकर्षतामध्यघेन पुरुषावप्यचक्ष्महि न ते तदुक्तं जगृहुर्न घटेतेति तस्य तत् बालस्योत्पाटनं तर्वोः केचिद् सन्दिग्धचेतसः उलूकलं विकर्षन्तं दाम्ना बद्धं स्वमात्मजं विलोक्यनन्दः प्रहसद्वदनो विमुमोचः गोपीभिस्तोभितोऽनृध्यत् भगवान् बालवत् क्वचित् उद्गायति क्वचिन्मुग्धः तद्वशोधारुयन्त्रवत् बिभर्ति क्वचिताज्ञप्तः पीठकोन्मानपादुकं बाहुक्षेपं च कुरुति स्वानां च प्रीतिमावहन् दर्शयन्स्तद्विधां लोक आत्मनो भृत्यवश्यतां व्रजस्यो वाहवैहर्षं भगवान् बालचेष्टितैः क्रीणीहि भोः फलानीति श्रुत्वा सत्वरमच्युतः फलार्ति धान्यमादाय ययो सर्वफलप्रदः फलविक्रयिणी तस्य च्युतधान्यं करद्वयं फलैरपूरयद्रत्नैः फलभाण्डमपूरि च सरीतीरगतं कृष्णं भग्नार्जुनमताह्वयत् रामं च रोहिणी देवी क्रीडन्तं बालकैर्भृशं नोपेयातां यथाहूतौ क्रीडासङ्गेन पुत्रकौ यशोधां प्रेषयामास रोहिणी पुत्रवत्सलां क्रीडन्तं सा सुतं बालैः अतिवेलं सहाग्रजं यशोदाजोहवित्कृष्णं पुत्रस्नेहस्नुतस्तनीं कृष्ण कृष्णारविन्दाक्ष तातयेः स्तनं पिब अलं विहारैः क्षुत्क्षान्तः क्रीडाश्रान्तोऽसि पुत्रक हे रामागच्छ ताताशु सानुजः कुलनन्दन प्रातरेव कृताहारः तद्भवान् भोक्तुमर्हति प्रतीक्षते त्वां दाशार्ह भोक्ष्यमानो व्रजाधिपः ये ह्यावयोः प्रियं देहि स्वगृहान् यात बालकाः धूलिधूसरिताङ्गस्त्वं पुत्रमज्जनमावग जन्मर्क्षमध्य भवतो विप्रेभ्यो देहि घाशुचिः पश्य पश्य वयस्यांस्ते मातृमृष्टान् स्वलङ्कृतान् त्वं च स्नातः कृताहारो विहरस्व स्वलङ्कृतः इत्थं यशोदा तमशेषशेखरं मत्वा सुतं स्नेहनिबद्धधीर्नृप हस्ते गृहीत्वा सह राममच्युतं नीत्वा स्ववाटं कृतवत्यतोधयम् गोपवृद्धा महोत्पातान् अनुभूय बृहद्वने नन्दाधयः समागम्य व्रजकार्यममन्त्रयन् तत्रोपनन्दनामाह गोपो ज्ञानवयोधिकः
देशकालार्थतत्त्वज्ञः प्रियकृद् रामकृष्णयोः उत्तातव्यमितोऽस्माभिः गोकुलस्य हितैषिभिः आयान्त्यत्र महोत्पाता बालानां नाशहेतवः मुक्तः कथञ्चिद् राक्षस्या बालज्ञा बालको हि यसौ हरेरनुगृहान्नूनम् अनश्चोपरि नापतत् चक्रवातेन नीतोऽयं दैत्येन विपदं वियते शिलायां पतितस्तत्र परित्रातः सुरेश्वरैः यन्नम्रियेत द्रुमयोः अन्तरं प्राप्य बालकः असावन्यतमो वापि तदप्यच्युतरक्षणं यावदौत्पातिकोरिष्टो व्रजं नाभिभवेदितः तावद्बालान् उपाधाय यास्यामो अन्यत्र सानुगाः वनं वृन्दावनं नाम पशव्यं नवकाननं गोपगोपी गवां सेव्यं पुण्याद्रितृणविरुधं तत्तत्राद्यैव यास्यामः शकटान्युक्तमाचिरं गोदनान्यग्रतो यान्तु भवतां यदि रोचते तच्छ्रुत्वैकधियो गोपाः साधु साध्वितिवादिनः व्रजान् स्वान् स्वान् समायुज्य ययुरूढपरिच्छदाः वृद्धान् बालान् स्त्रियो राजन् सर्वोपकरणानि च अनस्वारोप्य गोपाला येत्तार्तशरासनाः गोधनानि पुरस्कृत्य शृङ्गान्यापूर्य सर्वतः तूर्यघोषेण महता ययुः सह पुरोहिताः गोप्यो रूढरता नूत्न कुचकुङ्कुमकान्तयः कृष्णलीला जगुः प्रीता निष्ककण्ठ्यः सुवाससः तथा यशोधारोहिण्यो एकं शकटमास्तिते रेजतुः कृष्णरामाभ्यां तत्कथाश्रवणोत्सुके वृन्दावनं सम्प्रविश्य सर्वकालसुखावहं तत्र चक्रुर्व्रजावासं शकटैरर्धचन्द्रवते वृन्दावनं गोवर्धनं यमुनापुलिनानि च वीक्ष्यासीदुत्तमा प्रीति राममाधवयोर्नृप एवं व्रजौकसां प्रीतिं यच्छन्तो बालचेष्टितैः कलवाक्यै स्वकालेन वत्सपालो बभूवतुः अविदूरे व्रजभुवः सह गोपालधारकैः चारयामास तुर्वत्सान् नानाक्रीडापरिच्छदौ क्वचिद्वादयतो वेणुं क्षेपणैः क्षिपतः क्वचित् क्वचित् पादैः किङ्किणीभिः क्वचित् कृत्रिमगोवृषैः वृषायमानो नर्धन्तो युयुधाते परस्परम् अनुकृत्य ऋतैर्जन्तून् चेरतुः प्राकृतौ यथा कदाचित् यमुनातीरे वत्सांश्चारयतो स्वकैः वयस्यैः कृष्णबलयोः जिगांसुर्दैत्यागमते तं वत्सरूपिणं वीक्ष्य वत्सयूतगतं हरिः तर्शयन् बलदेवाय शनकैर्मुग्धैवासदते गृहीत्वा परपादाभ्यां सहलाङ्गूलमच्युतः भ्रामयित्वा कपित्ताग्रे ब्राहिणोद्गतजीवितं स कपित्तैर्महाकायः पाद्यमानैः पपातः तं वीक्ष्य विस्मिता बालाः शशंसु साधु साध्विति देवाश्च परिसन्तुष्टा बभूवुः पुष्पवर्षिणः तौ वत्सपालकौ भूत्वा सर्वलोकैकपालकौ स प्रातराशौ गोवत्सान् चारयन्तौ विचेरतुः
स्वं स्वं वत्सकुलं सर्वे पाययिष्यन्त एकदा गत्वा जलाशयाभ्याशं पाययित्वा पपुर्जलं ते तत्र ददृशुर्बाला महासत्त्वमवस्थितं तत्र सुर्व्रजनिर्भिन्नं गिरे शृङ्गमिवच्युतं स वै भको नाम महानसुरोपकरूपदृक् आगत्य सहसा कृष्णं तीक्ष्णतुण्डोग्रसद्बली कृष्णं महाबकग्रस्तं दृष्ट्वा रामादयोर्बकाः बभूवुरीन्द्रियाणीव विना प्राणं विचेतसः तं तालुमूलं प्रदहन्तमग्निवद् गोपालसूनुं पितरं जगद्गुरोः चच्छर्द सद्यो अधिरुषाक्षतम्बकग तुण्डेन हन्तुं पुनरभ्यपद्यत तमापतन्तं स निगृह्य तुण्डयोः दोर्भ्याम्बकं कंससकंसतां पतिः पश्यत्सु बालेषु दधारलीलया मुदा वगो वीरनवद्दिवौकसाम् तथा बकारीं सुरलोकवासिनः समाकिरन्नन्धनमल्लिकादिभिः समीढिरे चानकशङ्खसंस्तवैः तद्वीक्ष्य गोपालसुता विसिस्मिरे मुक्तं बकास्यादुपलभ्य बालका रामादयः प्राणमिवैन्द्रियो गणः स्थानागतं तं परिरभ्य निर्वृताः प्रणीय वत्सान् व्रजमेत्य दज्जगुः श्रुत्वा तद्विस्मिता गोपा गोप्यश्चातिप्रिया धृताः प्रेत्यागतमिवत्सुख्याद् ऐक्षन्त त्रिसिते क्षणाः अगोपतास्य बालस्य बहवो मृत्यवो भवन् अप्यासीद्विप्रियं तेषां कृतं पूर्वं यतो भयम् अताप्यभिभवन्त्येनं नैव ते घोरदर्शनाः जिगांसयैनमासाद्य नश्यन्त्यग्नौ पतङ्गवते अहो ब्रह्मविदां वाचो नासत्या सन्ति कर्हिचित् गर्गो यदाह भगवान् अन्वभावि तथैव तत् इति नन्दादयो गोपाः कृष्णरामकथां मुधा कुर्वन्तो रममानाश्च नाविन्दन् भववेदनाम् एवं विहारैः कौमारैः कौमारं जगतोर्व्रजे निलायनैः सेतुबन्धैः मर्कटोत्प्लवनादिभिः। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे वत्सभवतो नाम एकादशोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ श्रीगुरुभ्यो नमः। इति श्रीमद्भागवतमहापुराणं दशमस्कन्धः अथ द्वादशोऽध्यायः। श्रीशुक उवाच क्वचिद्वनाशाय मनोदधद्व्रजात् प्रातः समुत्थाय वयस्य वत्सपान् प्रबोधयन् शृङ्गरवेण चारुणा विनिर्गतो वत्सपुरःसरो हरिः तेनैव साकं पृतुका सहस्रशः स्निग्धा सुषिग्वेत्र विषाणवेनवः स्वान् स्वान् सहस्रोपरि संख्ययान्वितान् वत्सान् पुरस्कृत्य विनिर्ययुर्मुधा कृष्णवत्सैरसङ्ख्यातैः यूतीकृत्य स्ववत्सकान् चारयन्तोर्भलीलाभिः विजहृस्तत्र तत्र
फलप्रवालस्तबकसुमनः पिच्छतादुभिः काचकुञ्जामणिस्वर्ण भूषिताभ्यपूषयन् मुष्णन्तोऽन्योन्यशिक्याधीन् ज्ञातानारा च चिक्षिपुः तत्रत्याश्च पुनर्धूराद् हसन्तश्च पुनर्ददुः यदि दूरं गतः कृष्णो मनशोभेक्षणायतम् अहं पूर्वम् इति संस्पृश्य रेमिरे केचिद्वेणुन्वादयन्तो द्मान्तशृङ्गानि केचन केचिद्भृङ्गैः प्रगायन्तः कूजन्तः कोकिलैः परे विच्छायाभिप्रधावन्तो गज्जन्तः साधु हंसकैः बकैर्वुपविशन्तश्च नृत्यन्तश्च कलापिभिः विकर्षन्तः केशबालान् आरोहन्तश्च तैर्द्रुमान् विकुर्वन्तश्च तैः साकं प्लवन्तश्च पलाशिषु साकम्भेकैर्विलङ्घन्तः सरिप्रस्रवसम्प्लुताः विहसन्तः प्रतिच्छायाः शपन्तश्च प्रतिस्वनान् इत्थं सतां ब्रह्मसुखानुभूत्या दास्यं गतानां परदैवतेन मायाश्रितानां नरधारकेन साकं विजहृः कृतपुण्यपुञ्जाः यत्पादपांसोर्बहुजन्मकृच्छ्रतो धृतात्मवीर्यो हि भिरप्यलभ्यः स एव यदृग्विषयः स्वयं स्थितः किं वर्ण्यतेऽधिष्टमतो व्रजौकसाम् अथाघनामाभ्यपतन्महासुरः तेषां सुखक्रीडनवीक्षणाक्षमः नित्यं यदन्तर्निजजीवितेप्सुभिः पीतामृतैरप्यमरैः प्रतीक्ष्यते दृष्ट्वार्भकान् कृष्णमुखान् अघासुरः कंसानुशिष्टः स भकीबकानुजग अयं तु मे सोदरनाशकृतयोः द्वयोर्ममेनं सबलं हनिष्ये एते यदा मत्सुहृदोऽस्ति लापः कृतास्तथा नष्टसमाव्रजौकसः प्राणे गते वर्षमसुखानुचिन्ता प्रजासवः प्राणभृतो हि एते इति व्यवस्याजगरं बृहद्वपुः स योजनायाममहाद्रिपीवरं धृत्वाद्भुतं व्यात्ततगुहाननं तथा पतिव्यशेतग्रसनाशया कलह दरादरोष्टो जलदोत्तरोष्टो दर्याननान्तो गिरिशृङ्गदंश्रः द्वान्तान्तरास्यो वितधाद्वजिह्वः परुषानिलश्वासधवेक्षणोष्णः दृष्ट्वा तं तादृशं सर्वे मत्वा बृन्दावनश्रियं व्याताजकरतुण्डेन योत्प्रेक्षन्ते स्म लीलया अहो मित्राणि गदथ सत्त्वकूटं पुरस्थितम् अस्मत्सङ्ग्रसनव्यात व्यालतुण्डाय तेन वा सत्यं मर्ककरारक्त मुत्तराहनुवद्गणम् अदराहनुवद्रोधः तत्प्रदिच्छाययारुणम् प्रतिस्पर्धेते सृक्किभ्यां सव्यासव्येन गोदरे तुङ्गशृङ्गालयोऽप्येताः तद्धंश्राभिश्च पश्यत आस्तृतायाममार्गोऽयं रसनां प्रतिगर्जति येषामन्तर्गतं ध्वान्तम् एतद्धभ्यन्तराननं दावोष्णकरवाधोऽयं श्वासवद्भाति पश्यत
तद्दग्धसत्त्वधुर्गन्धोऽपि अन्तरामिषगन्धवत् अस्मात् किमत्र ग्रसितानि विष्टान् अयं तथा चेद् भगवद्विनङ्क्ष्यति क्षणाधनेनेति भगार्युषण्मुखम् वीक्ष्योद्धसन्तः करताडनैर्ययुः इत्थं मितोऽतज्ञमतज्ञभाषितं श्रुत्वा विचिन्त्येत्यमृषामृषायते रक्षोभिदित्वा किल भूतहृत्स्थितः स्वानां निरोद्धुं भगवान् मनोदधे तावत् प्रविष्टात् स्वसुरोधरान्तरम् परं न गीर्णा शिशवः सवत्साः प्रतीक्षमानेन भकारिवेषणं हतस्वकान्तस्मरणेन रक्षसा तान् वीक्ष्य कृष्णः सकलाभयप्रदो यनन्यनाथान् स्वकराधवच्युतान् दीनांश्च मृत्योर्जठराग्निकासान् गृह्णार्दितोद्दिष्टकृतेन विस्मितः कृत्यं किमत्रास्य कलस्य जीवनं न वामीषां च सतां विहिंसनं द्वयं कथं स्यादिति संविचिन्त्य तत् ज्ञात्वा विषत्तुण्डमशेषदृक्हरिः तदा गणच्छदा देवा भयादाहेति शुक्रुषुः जगृषुर्ये च कंसाध्यागा कौनपास्वगबान्धवाः तच्छ्रुत्वा भगवान् कृष्णः त्वव्ययः सार्भवत्सकं चूर्णीचिकीर्षो आरात्मानं तरसा ववृधे गले ततोऽतिकायस्य निरुद्धमार्गिणो युद्गीर्णदृष्टेर्भ्रमतस्वितस्ततः पूर्णोऽन्तरङ्गे पवनो निरुद्धो मूर्धन्विनिष्पाट्य विनिर्गतो बहिः तेनैव सर्वेषु बहिर्गतेषु प्राणेषु वत्सान् सुहृदः परेतान् दृष्ट्या स्वयोत्ताप्य तदन्वितः पुनः वक्त्रान् मुकुन्दो भगवान् विनिर्ययो पीनायि भोगोत्थितमद्भुतं महत् ज्योतिस्वधाम्ना ज्वलयद्दिशो दश प्रतीक्ष्य अवस्थितमीश निर्गमं विवेश तस्मिन् मिषतां दिवौकसां ततोऽतिहृष्टा स्वकृतो कृतार्हणं पुष्पैः सुराप्सरसश्च नर्तनैः गीतैः सुगावाद्यधराश्च वाद्यकैः स्तवैश्च विप्राजयनिस्वनैर्गणाः ततद्भुतस्तोत्रसुवाद्यगीतिका जयादिनैकोत्सवमङ्गलस्वनान् श्रुत्वा स्वधाम्नोऽध्यञ्च आगतोऽचिराद् दृष्ट्वा महिषस्य जगाम विस्मयम् राजन्नाजगरं चर्म शुष्कं वृन्दावने अद्भुतं व्रजौकसां बहुतितं बभूवा क्रीडगह्वरम् एतत् कौमारजं कर्म हरेरात्मा हि मोक्षणं मृत्योः पौकण्डके भाला दृष्ट्वोचुर्विस्मिता व्रजे नैतद्विचित्रं मनुजार्भमायिनः परावराणां परमस्य वेदसः अगोपि यत्स्पर्शनदौतपातकः प्रापात्मसाम्यं त्वसतां सुदुर्लभं सकृद्यधङ्गप्रतिमान्तराहिता मनोमयी भागवतीं ददौ गतिं स एव नित्यात्मसुखानुभूत्यभिव्युधस्त मायोऽन्तर्गतो हि किं पुनः सुत उवाच इत्थं द्विजा यादवदेवदत्तः श्रुत्वा स्वरातुश्चरितं विचित्रं पप्रच्छ भूयोऽपि तथैव पुण्यं वैयासकिं यन्निगृहीतचेताः राजोवाच
ब्रह्मन् कालान्तरकृतं तत्कालीनं कथं भवेत् यत्कौमारे हरिकृतं जगुः पौगण्डकेर्भकाः तद्ब्रूहि मे महायोगिन् परं कौतूहलं गुरो नूनं एतद्धरेर्येव माया भवति नान्यथा वयं धन्यतमालोके गुरोऽपि चक्रबन्धवः यत्पिबामो मुहुस्त्वत्तः पुण्यं कृष्णकथामृतं सूत उवाच इत्थं स्म पृष्टः स तु बादरायणिः तत्स्मारितानन्तहृताखिलेन्द्रियः कृच्छ्रात् पुनर्लब्धबहिर्दृशिशनैः प्रत्यागतं भागवतोत्तमोत्तम। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे 12. सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।